चतुष्षष्टितमः सर्गः। अन्वदादि आगमनम्। सुग्रीवेणैव मुक्तस्तु हृष्टोदधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत्। स प्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितः शूरैर्दिवमेवोत्पपातः। स यथैवागतः पूर्वं तथैव त्वरितं गतः निपत्य गगनाद् भूमौ तद्वनं प्रविवेशः। स प्रविष्टो मधुवनं ददर्श हरियूथपान् विमदानुत्थितान् सर्वान् नेहमानान् मधुदकम्। स तान् उपागमद्वीरौ बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णम् इदं हृष्टवदङ्गदम्। सौम्य रोषो न कर्तव्यो यदेभिरभिवारितः अज्ञानाद् रक्षिभिः क्रोधाद् भवन्तः प्रतिषेधिताः। युवराजस्त्वमीशश्च वनस्यास्य महाबल मौर्ख्यात् पूर्वं कृतो दोषस्तं भवान् क्षन्तुमर्हति। आख्यातं हि मया गत्वा पितृव्यस्य तवानघ इहोपयानं सर्वेषाम् एतेषां वनचारिणां। स त्वदागमनं श्रुत्वा सहैर्भिर्हरियूथपैः प्रहृष्टो न तु रुष्टोऽसौ वनं श्रुत्वा प्रदर्शितम्। प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तान् इति होवाच पार्थिवः। श्रुत्वा दधिमुखस्यैतद् वचनं श्लक्ष्णम् अङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः। शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूथपाः तत्क्षणं नेह नः स्थातुं कृते कार्ये परन्तपाः। पीत्वा मधु यथा कामं विश्रान्ता वनचारिणः किं शेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः सर्वे यथा मां वक्ष्यन्ति समेत्य हरियूथपाः तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहम्। नाज्ञापयितुमीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं मया। ब्रुवतश्चाङ्गदस्यैवं श्रुत्वा वचनम् अव्ययम् प्रहृष्टमनसो वाक्यम् इदमूचुर्वनौकसः। एवं वक्ष्यति को राजन् प्रभुः सन् वानरर्षभः ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते। तव चेदं सुसदृशं वाक्यं नान्यस्य कस्यचित् तन्नतिर्हि तवाख्याति भविष्यच्छुभयोग्यताम्। सर्वे वयमपि प्राप्तास्तत्र गन्तुं कृतक्षणाः। स यत्र हरिवीराणां सुग्रीवः पतिरव्ययः त्वया ह्यनुक्तैर्हरिभिर्नैव शक्यं पदात् पदम्। क्वचिद् गन्तुं हरिश्रेष्ठ ब्रूमः सत्यमिदं तु ते। एवं तु वदतां तेषाम् अङ्गद प्रत्यभाषत। बाढं गच्छामि इत्युक्त्वा खमुत्पेतु महाबलाः उत्पतन्तमनुत्पेतुः सर्वे ते हरियूथपाः। कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवाचलाः तेऽम्बरं सहसोत्पत्य वेगवन्तः प्लवङ्गमाः विनदन्तो महानादं घनावातेरिता यथा। अङ्गदे समनुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनम् समाश्वसिः भद्रं ते दृष्टा देवी न संशयः। नागन्तुमिह शक्यं तैरतीते समये हिनः न मत्सकाशमागच्छेत् कृत्ये हि विनिपातिते। युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः यद्यप्यकृतकृत्यानाम् ईदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः। पितृपैतामहं चैतत् पूर्वकैरभिरक्षितं न मे मधुवनं हन्यात्
अकृष्टप्लवगेश्वरः कौसल्या सुप्रजा राम समाश्वसिः सुव्रत दृष्टा देवी न सन्देहो न चान्येन हनूमता न ह्यन्यः कर्मणो हेतुः साधने अस्य हनूमतः हनूमतिः सिद्धिश्च मतिश्च मतिसत्तम व्यवसायश्च वीर्यं च सूर्ये तेज इव ध्रुवम् जाम्बवान् यत्र नेता स्यात् अङ्गदश्च बलेश्वरः हनुमांश्चाप्यधिष्ठाता न तस्य गतिरन्यथा मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रम ततः किल किला शब्दं तुश्रावासन्नम् अम्बरे हनुमत्कर्म दृप्तानां नर्दतां काननौकसां किष्किन्धामुपयातानां सिद्धिं कथयतामिव ततः श्रुत्वा निनादं तं कवीनां कपिसत्तमः आयताञ्चितलाङ्गूलः सोऽभवद्दृष्टमानसः आजग्मुस्ते अपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनुमन्तं च वानरं ते अङ्गदप्रमुखा वीरा प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवाय न्यवेदयत् निश्चितार्थस्ततस्तस्मिन् सुग्रीवा पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतं बहुमानादवैक्षत प्रीत्या च रममाणोऽथ राघव परवीरः बहुमानेन महता हनुमन्तम् अवैक्षत इति श्रीमद् रामायणे सुन्दरकाण्डे 64तमः सर्गः।